अन्नभ्यद्वितीये वायुस्तृतीया आदित्यश्च चतुर्थे चन्द्रमा पञ्चमचतुष्षष्ठे वरुणः सप्तमे बृहस्पतिरष्टमे मित्रो नवमे वरुणो दशम इन्द्र एकादशे विश्वे देवान् द्वादशे ॐ घृतस्य नाम रुद्रय्यदस्ति जिह्वा देवानां घृतस्य नाभिः वयं नाम प्रभ्रामाम घृतस्यास्मिन् यज्ञे धारयामानमोभिः उपब्रह्मा शरणवत्सस्य महारञ्जलुशृङ्गो ममीद्घोरयेतुत् चत्वारिशृङ्गात्रयो अस्य पादाद्वे शीर्षे सप्तहस्तादो अस्य त्रिधा बद्धो वृषभोरोरवीति महो देवो मध्यो धामन्ते विश्वं भुवनमधिश्रुतवन्तः सामुद्रे नद्यन्तरायुषे अपामनीके समिधेय आवृतस्तमश्याम मधुमन्तन्त ऊर्मिं स्वाहा ॐ ईं वीरं आविष्टुं सर्वं सर्वमेण भद्रं मृत्युमृत्युनाम्यम् अग्निभोग स्वाहा ॐ ईं उग्रवीरं आविष्टुं सर्वं सर्वमेण भद्रं मृत्युमृत्युनाम्यम् अग्निभोग स्वाहा ॐ ईं उग्रवीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं सर्वभेषणं भद्रं मृत्युमृत्युनाम्यहम् ह्रीं ॐ स्वाहा
विचक्रमे देवतादेवतं समोलस्य भागवते योगकासो यस्मिन्नावेदस्या यस्वन्नारोदासे विष्णुये राधत्तादिवे विलो योगै स्वाहा वस्तुतो देवे स्वादो राजि प्रेतावद्धन्दे ओर्मयेन्द्राय महारिक्मरतम् माता हिरण्यभवेद सर्वमिदां देवनारायण नमस्ते सर्वमिदां मातानि भवानां योगदायितानि समस्तभुजोमनो Shri Krishna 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 Shri Madhav Sarvam Shri Yogi Nayaka Sameta Shri Bhagavad Gita Dharma ki Jai